ओम श्री परमात्मने नमः अतः विद्योऽध्यायः सांख्ययोगः संजय उवाच तं तथा कृपया विष्टम् अश्रुपूनाङ्गुलेश्वरं विशीदन्तमिदं वाक्यम् उवाच मधुसूदना श्रीभगवानुवाच कृतस्वाकृष्मणमिदं विषमे समुपस्थितान् अनायजुस्तव स्वर्ग्यम् अकीचिकवरे अर्जुन क्लैव्यं वास मम स्वार्थ नायकत्वय्यपवर्तते शुद्धं बुद्धे दौर्बल्यं यत्तोत्तिष्ठपरन्तप अर्जुन उवाच कथं भीषमहं सङ्के पूर्णं च मधुसूदन इषिभिप्रतियोषामि कूजामयिसूदन गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं वैक्षमहि लोके हत्वा च कामास्तु गुरून् हैव पुञ्जीयभोगा हृदयप्रदितान् न चेत् विद्म कदरन्नो गरीयः हिर्वाजयेर्वानोञ्जयेहु ज्ञानेव हत्वा निर्जीनिशावः देवस्थिता प्रमुखे राष्ट्रः काबन्यदोषोपहत स्वभावः पश्यामिश्यान्दम्ब सम्मूढचेतः याश्चेयश्चामिश्चयं ब्रूहे जन्मे हिश्चिस्तेयं चार्वां त्वं प्रपन्नं न हि प्रपश्यामि मम गुरुज्ञान् यच्छुकमुच्चोषणमिन्द्रियाणाम् अवाद्यभूमा वसपर्मनुद्यान् राजं शुरानामपि चार्पत्यम् हरि ओम् थैंक्स फॉर वाचिंग.